ततः यस्मैकं तच्छके यमानो देवास इमहे सत्यधर्माणो अध्वरे यद्वो देवास आगुरे यज्ञजासो हवामः इंद्रा आग्नेद्या वा पृथिवी आप ओषधेशं पय ओषधेषु पयो दिव्यन्तरिक्षे पयोधाम पयस्पते प्रदिशः सन्तु मह्यम् ओम जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः परुषादति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभृत दुर्गान् विश्वा ओश्च पृथ्वी बहुलान गुर्वे भवातोकायतनयाजिषंयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननामोनिषिक्तं तवे इन्द्रविष्णोरनुसन्तरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् ओम रात्रे व्यख्यतायते पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो ओदिता ओर्वप्रा अमर्त्या निवतो ओ देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुस्वसा आरमस्कृतोषसं देव्या आयते अपे दुहासते तमाः सानो अद्य यस्या आवयन्निते यामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामा आसो अवीक्षत निबध्वन्तो निपक्षिणाः निस्येनासश्चिदद्दिनाः यावया आवृक्या अवृकं यवयस्ते नमो ऊर्म्ये अथा आनसुतरा भव उपमापे पिषत्तव कृष्णं व्यक्तमस्थिता उषारुणे वा यातया उपाते गा इवाका रात्रिस्तो मन्न दिव्युषे ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मआवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां व्रतमत्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तवां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुद उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुरादर्शां नित्यपुष्टाङ्करेषणीं ईश्वरीकुं सर्वभूतानां तामिहोपक्वये श्रियं मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मये श्रेयस्त्रयतां निशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि च क्लीतवसमे गृहे न च देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गर्चं च श्रीकामस्तततं जपेत् आनन्दः कर्दमश्चैव च क्लेत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीरेव देवता पद्मानने पद्मभूरो पद्माक्षे पद्मसंभवे चपलाय नमः ओं मन्दन्ये नमः ओं भेट्ये नमः ओं यूपाय नमः ओं प्राक्वंशाय नमः ओं कुञ्चिकाय नमः ओं रश्मये नमः ओं अंशवे नमः ओं दोभ्याय नमः ओं वारुणोदयाय नमः ओं पव्ये नमः ओं कुताय नमः ओं आप्तोर्यामाय नमः ओं द्रोणकलशाय नमः ओं मैत्रावरुणाय नमः ओं आश्विनाय नमः ओं पार्तनेवताय नमः ओं मन्ध्ये नमः ओं हानियोजनाय नमः ओं प्रतिप्रस्थानाय नमः ओं शुक्राय नमः ओं सौमेधिन्ये नमः ओं समिधे नमः ओं समाये नमः ओं होत्रे नमः ओं अध्वर्ये षड्गुश्च पशोन्मे गोपाय द्विपादो ये चतुष्पदः अष्टाशपाश्चय इहाग्ने ये चेकशपा आशुगाः सप्रदसभां मे गोपाय एतसाय यमृषयस्ते विदा विदुः ऋतस्सामान्यजोगुंषे साहिस्त्रेरमृता सतां मानो हि गुंसेज्जातवेदो गामश्वं पुरुषं जगत्
अभिप्रदग्न आगहि श्रिया मा परिपातय सम्राजं च विराजं च अभिश्रेर्यातनो गृहे लक्ष्मी राष्ट्रस्य या मुखे तया मासगुं सृजामसि। परिवार देवता समेत श्री वाराही देव्यै नमः। नीराजनं दर्शयामि। नीराजना